भद्रं कर्णे शृणुयाम देवाः भद्रं पश्यमाक्षभृजदत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः उयशमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ लं नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। अर्धं वच्मि सत्यं वच्मि, अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवानूचानमवशिष्यम् अवपुरस्तात्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवचोद्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि सभन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दात्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयिमेष्यसि, सर्वं जगदिदं त्वयि प्रत्येति, त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्परिमितापदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारे स्थितोऽसि नित्यम्, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यम्, त्वं ब्रह्मात्तं विष्णुस्तं रुद्रस्तमिन्द्रस्तम् इन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्सुभरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्ध्येन्दुलसितं तारेण वृद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुंहिता सन्धिः सैषा गणेशी विद्या गणकऋषिः नृचद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।
एकदन्तं चतुर्हस्तं पाशभङ्कुशधारिणौ रथं च वरदं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णगुं सुरक्तं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्पदम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ॐ नमो उरातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराजैकदन्ताय विघ्नवि शुक्लामन्दरतरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये मम पात्रसमस्ता धृतक्षयद्वारा परमेश्वरप्रीत्यर्थं शुभशम्भोसाज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयप्रार्थेषु यतवराहकल्पे वैवत्सुतमन्वन्तरेष्टाविंशतितमेकलीगे प्रथमपादेशाल्मलेद्वीपे बृहदारण्यक्षेत्रे मेरोः दक्षिणे पार्श्वे विन्ध्यश्च पश्चिमे पार्श्वे समुद्रमध्ये यूरोपाखण्डे लण्डन् महानगरे वर्तमाने व्यावहारिके षष्ट्याः संवत्सराणां मध्ये इदानीं मङ्गलकर मन्मथनाम संवत्सरे दक्षिणायणे हिमन्तरुतौ धनुर्मासे शुक्लपक्षे चतुर्थ्यां त्रिपदितौ वासरः वासरस्थ सौम्य सुवासरयुक्तायां शतभिषा नक्षत्र संयुक्तायां शुभयोग शुभकरण शुभलग्न इत्यादि एवं सद्गुणविशेषण विशिष्टायां वर्तमानायां शुभदिदर्शदेवदेवस्य आदिदेवस्य अद्भुतरूपस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य चतुर्थी पूजनकरा श्रीवल्लभाम्बिका समेत महाशक्तिरस्वामिनः अन्पिन्ने धनुर्मास चतुर्थी दिने सायङ्काले विशेष पूजा मध्ये वसन्तमण्डप पूजा मध्ये पुष्पार्चना कर्मणि कर्तॄणां शिवगोत्रोद्भवस्य निकामे निकामे नः पर्जन्यः पर्जन्यो नो निकामे नि
निकामे निकाम इति निकामे निकामे नः पर्जन्यः पर्जन्यो नो नः पर्जन्यो वर्षद वर्षद पर्जन्यो नो नः पर्जन्यो वर्षद पर्जन्यो वर्षद वर्षद पर्जन्यो नः पर्जन्यो वर्षद फलिन्यः फलिन्यो वर्षद पर्जन्यः पर्जन्यो वर्षद फलिन्यः वर्षद फलिन्यः फलिन्यो वर्षद वर्षद फलिन्यो नो नः फलिन्यो वर्षद वर्षद फलिन्यो नः फलिन्यो नो नः फलिन्यः फलिन्यो नवोषधयोषधयो नः फलिन्यः फलिन्यो नवोषधयः नवोषधयोषधयो नो नवोषधयः पच्यन्ताम् पच्यन्ताम् ओषधयो नो नः ओषधयः पच्यन्ताम् ओषधयः पच्यन्ताम् पच्यन्तामोषधयोषधयः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्तामोषधयः ओषधयः पच्यन्ताम् योगक्षेमः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नो नो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो नः कल्पताम् कल्पताम् नो योगक्षेमो योगक्षेमो नः कल्पताम् योगक्षेम इति योगक्षेमः नः कल्पताम् कल्पताम् नो नः कल्पताम् कल्पतामिति कल्पताम् हरिः ॐ निगन्तखलरयस्त्वल प्रकटन समचित समय समपनत कृतक धर कृतक मन पवन वचन समधिगत प्रकृत परिणय महविधि सरभद्र विचलित हरिविधि हरिहय हरिदधिपति मुख सुरदति परिवर्त निज निकट तदस्य पणव पणह वीणा वेण मर्धर दर्धर जर्झर झल्लर ताडक ताडक गर्गरिकादि बहुविध साधनस्य नटत दिगत गायमान भूषा प्रबन्ध गन्धान् दुबन्ध बन्धरि नगन्धर्व कलकुल कलिल निज निकट देशस्याम् आदिदेवस्याद्भुतरूपस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य वाञ्छित फलदायकस्य चतुर्थि पूजन प्रीतिकरस्य ओंकार रूपस्य चिन्मय स्वरूपस्य वरसिद्धि वल्लभाम्बिका समेत महाशक्ति विघ्नेश्वर स्वामिनः अस्मिन् मन्मथ वर्षे धनुर्मासे चतुर्थी दिने सायङ्काले विशेष वसन्त मण्डप पूजा मध्ये सम्भाविता मंत्रलोप तंत्रलोप क्रियालोप न्यूनातिरेका विस्मृते विद्यपराध प्रयुक्ता सर्वे दोषाः सद्येव शान्ततमा भूया सुरति भवन्तो महान्तो निगृह्णन्तो अस्मिन् दिने उभयकर्तॄणाम् आगतानागतभक्तमहाजनानां च इतोऽपि महदैश्वर्यावाप्तिः आचन्द्रार्कवंशाभिवृद्धिसिद्धिः पदे पदे क्षेमाभिवृद्धिसिद्धिः विद्यार्थीनां सकलविद्यापारङ्गतासिद्धिः उद्वाहार्थीनाम् उचितकाले उद्वाहमङ्गलभाग्यप्राप्तिः पुत्रार्थीनाम् पुत्रलाभकरसिद्धिः धनार्थीनां धनलाभकरसिद्धिः लोके सुवृष्टिप्राप्तिः सत्याभिवृद्धिसिद्धिः लोककल्याणसमृद्धिर्भूयासुरति भवन्तो महान्तानिगृह्णन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु अयं धर्मः उत्तरोत्तराभिवृद्धिरस्तु देवदेवोत्तमा देवता सार्वभौमादियादि भव देवाराधिगानम् अवधारय பண்டும்
Thank you.
संजीव संजीव श्री भगवत्